श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। श्रीहरये नमः। श्रीहरये नमः। श्रीहरये नमः। जानकीकान्तस्मरणं जय जय राम राम। द्वाविंशः सर्गः। द्वाविंशः सर्गः। मासद्वयावधिकरणम्। मासद्वयावधिकरणम्। सीताया वचनं श्रुत्वा। सीताया वचनं श्रुत्वा। परुषं राक्षसाधिपः। परुषं राक्षसाधिपः। सीताया वचनं श्रुत्वा। सीताया वचनं श्रुत्वा। परुषं राक्षसाधिपः। परुषं राक्षसाधिपः। प्रत्युवाच ततः सीतां। प्रत्युवाच ततः सीतां। विप्रियं प्रियदर्शनां। विप्रियं प्रियदर्शनां। प्रत्युवाच ततः सीतां। प्रत्युवाच ततः सीतां। विप्रियं प्रियदर्शनां। विप्रियं प्रियदर्शनां। सीताया वचनं श्रुत्वा परुषं राक्षसाधिपः प्रत्युवाच ततः सीतां विप्रियं प्रियदर्शनां। यथा यथा सान्त्वयिता। यथा यथा सान्त्वयिता। वश्यस्त्रीणां तथा तथा। वश्यस्त्रीणां तथा तथा। यथा यथा सान्त्वयिता। यथा यथा सान्त्वयिता। वश्यस्त्रीणां तथा तथा। वश्यस्त्रीणां तथा तथा। यथा यथा प्रियं वक्ता। यथा यथा प्रियं वक्ता। परिभूतस्तथा तथा। परिभूतस्तथा तथा। यथा यथा प्रियं वक्ता। यथा यथा प्रियं वक्ता। परिभूतस्तथा तथा। परिभूतस्तथा तथा। यथा यथा सान्त्वयिता वश्यस्त्रीणां तथा तथा। यथा यथा प्रियं वक्ता परिभूतस्तथा तथा। सन्नियच्छति मे क्रोधम्। सन्नियच्छति मे क्रोधम्। त्वयि कामः समुत्थितः। त्वयि कामः समुत्थितः। सन्नियच्छति मे क्रोधम्। सन्नियच्छति मे क्रोधम्। त्वयि कामः समुत्थितः। त्वयि कामः समुत्थितः। द्रवतो मार्गमासाद्य। द्रवतो मार्गमासाद्य। हयानिव सुसारथिः। हयानिव सुसारथिः। द्रवतो मार्गमासाद्य। द्रवतो मार्गमासाद्य। हयानिव सुसारथिः। हयानिव सुसारथिः। सन्नियच्छति मे क्रोधं त्वयि कामसमुत्थितः। द्रवतो मार्गमासाद्य हयानिव सुसारथिः। वामकामो मनुष्याणां। वामकामो मनुष्याणां। यस्मिन् किल निबध्यते। यस्मिन् किल निबध्यते। वामकामो मनुष्याणां। वामकामो मनुष्याणां। यस्मिन् किल निबध्यते। यस्मिन् किल निबध्यते। जने तस्मिंस्त्वनुक्रोशः। जने तस्मिंस्त्वनुक्रोशः। स्नेहश्च किल जायते। स्नेहश्च किल जायते। जने तस्मिंस्त्वनुक्रोशः। जने तस्मिंस्त्वनुक्रोशः। स्नेहश्च किल जायते। स्नेहश्च किल जायते। वामकामो मनुष्याणां यस्मिन् किल निबध्यते। जने तस्मिंस्त्वनुक्रोशः स्नेहश्च किल जायते। एतस्मात् कारणान्न त्वाम्। एतस्मात् कारणान्न त्वाम्। घातयामि वरानने। घातयामि वरानने। एतस्मात् कारणान्न त्वाम्। एतस्मात् कारणान्न त्वाम्। घातयामि वरानने। घातयामि वरानने। वधार्हाम् अवमानार्हाम् वदार्हाम् अवमानार्हाम् मिथ्या प्रवजिते रताम् मिथ्या प्रवजिते रताम् वधार्हाम् अवमानार्हाम् वदार्हाम् अवमानार्हाम् मिथ्या प्रवजिते रताम् मिथ्या प्रवजिते रताम्। एतस्मात् कारणान्न त्वाम् घातयामि वरानने वदार्हाम् अवमानार्हाम् मिथ्या प्रवजिते रताम्। परुषाणीह वाक्यानि परुषाणीह वाक्यानि यानि यानि ब्रवीषि माम् यानि यानि ब्रवीषि माम् परुषाणीह वाक्यानि परुषाणीह वाक्यानि यानि यानि ब्रवीषि माम् यानि यानि ब्रवीषि माम् तेषु तेषु वधो युक्तः तेषु तेषु वधो युक्तः तव मैथिलि दारुणः तव मैथिलि दारुणः तेषु तेषु वधो युक्तः तेषु तेषु वधो युक्तः तव मैथिलि दारुणः तव मैथिलि दारुणः। परुषाणीह वाक्यानि यानि यानि ब्रवीषि माम् तेषु तेषु वधो युक्तः तव मैथिलि दारुणः। एवमुक्त्वा तु वैदेहीं एवमुक्त्वा तु वैदेही रावणो राक्षसाधिपः रावणो राक्षसाधिपः एवमुक्त्वा तु वैदेहीं एवमुक्त्वा तु वैदेही रावणो राक्षसाधिपः रावणो राक्षसाधिपः क्रोधसंरम्भसंयुक्तः क्रोधसंरम्भ संयुक्तः सीतामुत्तरमब्रवीत् सीतामुत्तरमब्रवीत् क्रोधसंरम्भसंयुक्तः क्रोधसंरम्भ संयुक्तः सीतामुत्तरमब्रवीत् सीतामुत्तरमब्रवीत्। एवमुक्त्वा तु वैदेही रावणो राक्षसाधिपः क्रोधसंरम्भ संयुक्तः सीतामुत्तरमब्रवीत्। द्वौ मासौ रक्षितौ यो मे द्वौ मासौ रक्षितौ यो मे यो वधिस्ते मया कृतः यो वधिस्ते मया कृतः द्वौ मासौ रक्षितौ यो मे द्वौ मासौ रक्षितौ यो मे यो वधिस्ते मया कृतः यो वधिस्ते मया कृतः। ततः शयनमारोह ततः शयनमारोह मम त्वं वरवर्णिनि मम त्वं वरवर्णिनि ततः शयनमारोह ततः शयनमारोह मम त्वं वरवर्णिनि मम त्वं वरवर्णिनि। द्वौ मासौ रक्षितौ यो मे यो वधिस्ते मया कृतः ततः शयनमारोह मम त्वं वरवर्णिनि। द्वाभ्याम् ऊर्ध्वं तु मासाभ्याम् द्वाभ्याम् ऊर्ध्वं तु मासाभ्याम् भर्तारं मामनिच्छति भर्तारं मामनिच्छति द्वाभ्याम् ऊर्ध्वं तु मासाभ्याम् द्वाभ्याम् ऊर्ध्वं तु मासाभ्याम् भर्तारं मामनिच्छति भर्तारं मामनिच्छति। मम त्वां प्रातराशार्थम् मम त्वां प्रातराशार्थम् आलभन्ते महानसे आलभन्ते महानसे मम त्वां प्रातराशार्थम् मम त्वां प्रातराशार्थम् आलभन्ते महानसे आलभन्ते महानसे। द्वाभ्याम् ऊर्ध्वं तु मासाभ्याम् भर्तारं मामनिच्छति मम त्वां प्रातराशार्थम् आलभन्ते महानसे। तां तज्यमानां सम्प्रेक्ष्य तां तज्यमानां सम्प्रेक्ष्य राक्षसेन्द्रेण जानकीं राक्षसेन्द्रेण जानकीं तां तर्ज्यमानां सम्प्रेक्ष्य तां तर्ज्यमानां सम्प्रेक्ष्य। राक्षसेन्द्रेण जानकीम्। राक्षसेन्द्रेण जानकी। देवगन्धर्वकन्यास्ता। देवगन्धर्वकन्यास्ता। विषेधुर्विपुलेक्षणाः। विषेधुर्विपुलेक्षणाः। देवगन्धर्वकन्यास्ता। देवगन्धर्वकन्यास्ता। विषेधुर्विपुलेक्षणाः। विषेधुर्विपुलेक्षणाः। तां तज्यमानां सम्प्रेक्ष्य राक्षसेन्द्रेण जानकी देवगन्धर्वकन्यासा विषेधुर्विपुलेक्षणाः। ओष्ठप्रकारैरपरा। ओष्ठप्रकारैरपरा। वक्त्रैर्नेत्रैस्तथापराः। वक्त्रैर्नेत्रैस्तथा पराः। ओष्ठप्रकारैरपरा। ओष्ठप्रकारैरपरा। वक्त्रैर्नेत्रैस्तथापराः। वक्त्रैर्नेत्रैस्तथा पराः। सीतामाश्वासयामासुः। सीतामाश्वासयामासुः। तर्जितां तेन रक्षसा। तर्जितां तेन रक्षसा। सीतामाश्वासयामासुः। सीतामाश्वासयामासुः। तर्जितां तेन रक्षसा। तर्जितां तेन रक्षसा। ओष्ठप्रकारैरपरा वक्त्रैर्नेत्रैस्तथा पराः। सीतामाश्वासयामासुः। तर्जितां तेन रक्षसा। ताभिराश्वासिता सीता। ताभिराश्वासिता सीता। रावणं राक्षसाधिपम्। रावणं राक्षसाधिपम्। ताभिराश्वासिता सीता। ताभिराश्वासिता सीता। रावणं राक्षसाधिपम्। रावणं राक्षसाधिपम्। उवाचात्महितं वाक्यम्। उवाचात्महितं वाक्यम्। वृत्तशौण्डीर्यगर्वितम्। वृत्तशौण्डीर्यगर्वितम्। उवाचात्महितं वाक्यम्। उवाचात्महितं वाक्यम्। वृत्तशौण्डीर्यगर्वितम्। वृत्तशौण्डीर्यगर्वितम्। ताभिराश्वासिता सीता रावणं राक्षसाधिपम्। उवाचात्महितं वाक्यम्। वृत्तशौण्डीर्यगर्वितम्। नूनं न ते जनः कश्चिद्। नूनं न ते जनः कश्चिद्। अस्ति निःश्रेयसे स्थितः। अस्ति निःश्रेयसे स्थितः। नूनं न ते जनः कश्चिद्। नूनं न ते जनः कश्चिद्। अस्ति निःश्रेयसे स्थितः। अस्ति निःश्रेयसे स्थितः। निवारयति यो न त्वाम्। निवारयति यो न त्वाम्। कर्मणोऽस्माद्विगर्हितात्। कर्मणोऽस्माद्विगर्हितात्। निवारयति यो न त्वाम्। निवारयति यो न त्वाम्। कर्मणोऽस्माद्विगर्हितात्। कर्मणोऽस्माद्विगर्हितात्। नूनं न ते जनः कश्चिद्। अस्ति निःश्रेयसे स्थितः। निवारयति यो न त्वाम्। कर्मणोऽस्माद्विगर्हितात्। मां हि धर्मात्मनः पत्नीं। मां हि धर्मात्मनः पत्नीं। शचीमिव शचीपतेः। शचीमिव शचीपतेः। मां हि धर्मात्मनः पत्नीं। मां हि धर्मात्मनः पत्नीं। शचीमिव शचीपतेः। शचीमिव शचीपतेः। त्वदन्यस्त्रिषु लोकेषु। त्वदन्यस्त्रिषु लोकेषु। प्रार्थयेन्मनसापि कः। प्रार्थयेन्मनसापि कः। त्वदन्यस्त्रिषु लोकेषु। त्वदन्यस्त्रिषु लोकेषु। प्रार्थयेन्मनसापि कः। प्रार्थयेन्मनसापि कः। मां हि धर्मात्मनः पत्नीं शचीमिव शचीपतेः। त्वदन्यस्त्रिषु लोकेषु प्रार्थयेन्मनसापि कः। राक्षसाधम रामस्य। राक्षसाधम रामस्य। भार्याममिततेजसः। भार्याममिततेजसः। राक्षसाधम रामस्य। राक्षसाधम रामस्य। भार्याममिततेजसः। भार्याममिततेजसः। उक्तवानसि यत्पापम्। उक्तवानसि यत्पापम्। क्व गतस्तस्य मोक्षसे। क्व गतस्तस्य मोक्ष्यसे। उक्तवानसि यत्पापम्। उक्तवानसि यत्पापम्। क्व गतस्तस्य मोक्षसे। क्व गतस्तस्य मोक्ष्यसे। राक्षसादम रामस्य भार्याममिततेजसः। उक्तवानसि यत्पापम् क्व गतस्तस्य मोक्ष्यसे। यथा दृप्तश्च मातङ्गः। यथा दृप्तश्च मातङ्गः। शशश्च सहितौ वने। शशश्च सहितौ वने। यथा दृप्तश्च मातङ्गः। यथा दृप्तश्च मातङ्गः। शशश्च सहितौ वने। शशश्च सहितौ वने। तथा द्विरदवद्रामः। तथा द्विरदवद्रामः। त्वं नीच शशवत् स्मृतः। त्वं नीच शशवत् स्मृतः। तथा द्विरदवद्रामः। तथा द्विरदवद्रामः। त्वं नीच शशवत् स्मृतः। त्वं नीच शशवत् स्मृतः। यथा दृप्तश्च मातङ्गः शशश्च सहितौ वने तथा द्विरदवद्रामः त्वं नीच शशवत् स्मृतः। स त्वमिक्ष्वाकुनाथं वै। स त्वमिक्ष्वाकुनाथं वै। क्षिपन्निह न लज्जसे। क्षिपन्निह न लज्जसे। स त्वमिक्ष्वाकुनाथं वै। स त्वमिक्ष्वाकुनाथं वै। क्षिपन्निह न लज्जसे। क्षिपन्निह न लज्जसे। चक्षुषोर्विषयं तस्य। चक्षुषोर्विषयं तस्य। न तावदुपगच्छसि। न तावदुपगच्छसि। चक्षुषोर्विषयं तस्य। चक्षुषोर्विषयं तस्य। न तावदुपगच्छसि। न तावदुपगच्छसि। स त्वमिक्ष्वाकुनाथं वै क्षिपन्निह न लज्जसे। चक्षुषोर्विषयं तस्य न तावदुपगच्छसि। इमे ते नयने क्रूरे। इमे ते नयने क्रूरे। विरूपे कृष्णपिङ्गले। विरूपे कृष्णपिङ्गले। इमे ते नयने क्रूरे। इमे ते नयने क्रूरे। विरूपे कृष्णपिङ्गले। विरूपे कृष्णपिङ्गले। क्षितौ न पतितैकस्मात्। क्षितौ न पतितैकस्मात्। मामनार्यनिरीक्षतः। मामनार्यनिरीक्षतः। क्षितौ न पतितेकस्मात्। क्षितौ न पतितैकस्मात्। मामनार्यनिरीक्षतः। मामनार्यनिरीक्षतः। इमे ते नयने क्रूरे विरूपे कृष्णपिङ्गले। क्षितौ न पतितैकस्मात् मामनार्यनिरीक्षतः। तस्य धर्मात्मनः पत्नी। तस्य धर्मात्मनः पत्नी। स्नुषां दशरथस्य च। स्नुषां दशरथस्य च। तस्य धर्मात्मनः पत्नी। तस्य धर्मात्मनः पत्नी। स्नुषां दशरथस्य च। स्नुषां दशरथस्य च। कथं व्याहरतो मां ते। कथं व्याहरतो मां ते। न जिह्वा व्यवशीर्यते। न जिह्वा व्यवशीर्यते। कथं व्याहरतो मां ते। कथं व्याहरतो मां ते। न जिह्वा व्यवशीर्यते। न जिह्वा व्यवशीर्यते। तस्य धर्मात्मनः पत्नी स्नुषा दशरथस्य च। कथं व्याहरतो मां ते। न जिह्वा व्यवशीर्यते। असन्देशातु रामस्य। असन्देशातु रामस्य। तपसश्चानुपालनात्। तपसश्चानुपालनात्। असन्देशातु रामस्य। असन्देशातु रामस्य। तपसश्चानुपालनात्। तपसश्चानुपालनात्। न त्वां कुर्मि दशग्रीव। न त्वां कुर्मि दशग्रीव। भस्म भस्मार्ह तेजसा। भस्म भस्मार्ह तेजसा। न त्वां कुर्मि दशग्रीव। न त्वां कुर्मि दशग्रीव। भस्म भस्मार्ह तेजसा। भस्म भस्मार्ह तेजसा। असन्देशातु रामस्य तपसश्चानुपालनात्। न त्वां कुर्मि दशग्रीव। भस्म भस्मार्ह तेजसा। नापि। नापहर्तुमहं शक्या। नापहर्तुमहं शक्या। तस्य रामस्य धीमतः। तस्य रामस्य धीमतः। नापहर्तुमहं शक्या। नापहर्तुमहं शक्या। तस्य रामस्य धीमतः। तस्य रामस्य धीमतः। विधिस्तव वधार्ताय। विधिस्तव वधार्ताय। विहितो नात्र संशयः। विहितो नात्र संशयः। विधिस्तव वधार्थाय। विधिस्तव वधार्ताय। विहितो नात्र संशयः। विहितो नात्र संशयः। नापहर्तुमहं शक्या तस्य रामस्य धीमतः। विधिस्तव वधार्ताय विहितो नात्र संशयः। शूरेण दनदभ्रात्रा। शूरेण दनदभ्रात्रा। बलै समुदितेन च। बलै समुदितेन च। शूरेण धनदभ्रात्रा। शूरेण धनदभ्रात्रा। बलै समुदितेन च। बलै समुदितेन च। अपोह्य रामं कस्माद्दि। अपोह्य रामं कस्माद्दि। दारचौर्यं त्वया कृतम्। दारचौर्यं त्वया कृतम्। अपोह्य रामं कस्माद्दि। अपोह्य रामं कस्माद्दि। दारचौर्यं त्वया कृतम्। दारचौर्यं त्वया कृतम्। शूरेण धनदभ्रात्रा बलै समुदितेन च। अपोह्य रामं कस्माद्दि दारचौर्यं त्वया कृतम्। सीताया वचनं श्रुत्वा। सीताया वचनं श्रुत्वा। रावणो राक्षसाधिपः। रावणो राक्षसाधिपः। सीताया वचनं श्रुत्वा। सीताया वचनं श्रुत्वा। रावणो राक्षसाधिपः। रावणो राक्षसाधिपः। विवृत्य नयने क्रूरे। विवृत्य नयने क्रूरे। जानकीमन्ववैक्षत। जानकीमन्ववैक्षत। विवृत्य नयने क्रूरे। विवृत्य नयने क्रूरे। जानकीमन्ववैक्षत। जानकीमन्ववैक्षत। सीताया वचनं श्रुत्वा रावणो राक्षसाधिपः। विवृत्य नयने क्रूरे जानकीमन्ववैक्षत। नीलजीमूतसङ्काशः। नीलजीमूतसङ्काशः। महाभुजशिरोधरः। महाभुजशिरोधरः। नीलजीमूतसङ्काशः। नीलजीमूतसङ्काशः। महाभुजशिरोधरः। महाभुजशिरोधरः। सिंहसत्त्वगतिः श्रीमान्। सिंहसत्त्वगतिः श्रीमान्। दीप्तजिह्वाग्रलोचनः। दीप्तजिह्वाग्रलोचनः। सिंहसत्त्वगतिः श्रीमान्। सिंहसत्त्वगतिः श्रीमान्। दीप्तजिह्वाग्रलोचनः। दीप्तजिह्वाग्रलोचनः। नीलजीमूतसङ्काशः। महाभुजशिरोधरः। सिंहसत्त्वगतिः श्रीमान्। दीप्तजिह्वाग्रलोचनः। चलाग्रमुकुटप्रांशुः। चलाग्रमुकुटप्रांशुः। चित्रमाल्यानुलेपनः। चित्रमाल्यानुलेपनः। चलाग्रमुकुटप्रांशुः। चलाग्रमुकुटप्रांशुः। चित्रमाल्यानुलेपनः। चित्रमाल्यानुलेपनः। रक्तमाल्याम्बरधरः। रक्तमाल्याम्बरधरः। तप्ताङ्गदविभूषणः। तप्ताङ्गदविभूषणः। रक्तमाल्याम्बरधरः। रक्तमाल्याम्बरधरः। तप्ताङ्गदविभूषणः। तप्ताङ्गदविभूषणः। चलाग्रमुकुटप्रांशुः। चित्रमाल्यानुलेपनः। रक्तमाल्याम्बरधरः। तप्ताङ्गदविभूषणः। श्रोणीसूत्रेण महता। श्रोणीसूत्रेण महता। मेचकेन सुसंवृतः। मेचकेन सुसंवृतः। श्रोणीसूत्रेण महता। श्रोणीसूत्रेण महता। मेचकेन सुसंवृतः। मेचकेन सुसंवृतः। अमृतोत्पादनद्देन। अमृतोत्पादनद्देन। भुजगेनेव मन्दरः। भुजगेनेव। तेनेव मन्दरः। अमृतोत्पादनद्धेन। अमृतोत्पादनद्देन। भुजगेनेव मन्दरः। भुजगेनेव मन्दरः। श्रोणिसूत्रेण महता मेचकेन सुसंवृतः। अमृतोत्पादनद्देन भुजगेनेव मन्दरः। द्वाभ्यां सपरिपूर्णाभ्यां। द्वाभ्यां सपरिपूर्णाभ्यां। भुजाभ्यां राक्षसेश्वरः। भुजाभ्यां राक्षसेश्वरः। द्वाभ्यां सपरिपूर्णाभ्यां। द्वाभ्यां सपरिपूर्णाभ्यां। भुजाभ्यां राक्षसेश्वरः। भुजाभ्यां राक्षसेश्वरः। शुशुभे चलसङ्काशः। शुशुभे चलसङ्काशः। शृङ्गाभ्यामिव मन्दरः। शृङ्गाभ्यामिव मन्दरः। शुशुभे चलसङ्काशः। शुशुभे चलसङ्काशः। शृङ्गाभ्यामिव मन्दरः। शृङ्गाभ्यामिव मन्दरः। द्वाभ्यां सपरिपूर्णाभ्यां भुजाभ्यां राक्षसेश्वरः। शुशुभे चलसङ्काशः। शृङ्गाभ्यामिव मन्दरः। तरुणादित्यवर्णाभ्यां। तरुणादित्यवर्णाभ्यां। कुण्डलाभ्यां विभूषितः। कुण्डलाभ्यां विभूषितः। तरुणादित्यवर्णाभ्यां। तरुणादित्यवर्णाभ्यां। कुण्डलाभ्यां विभूषितः। कुण्डलाभ्यां विभूषितः। रक्तपल्लवपुष्पाभ्यां। रक्तपल्लवपुष्पाभ्यां। अशोकाभ्यामिवाचलः। अशोकाभ्यामिवाचलः। रक्तपल्लवपुष्पाभ्यां। रक्तपल्लवपुष्पाभ्यां। अशोकाभ्यामिवाचलः। अशोकाभ्यामिवाचलः। तरुणादित्यवर्णाभ्यां कुण्डलाभ्यां विभूषितः। रक्तपल्लवपुष्पाभ्याम् अशोकाभ्यामिवाचलः। सकल्पवृक्षप्रतिमो। सकल्पवृक्षप्रतिमो। वसन्त इव मूर्तिमान्। वसन्त इव मूर्तिमान्। सकल्पवृक्षप्रतिमो। सकल्पवृक्षप्रतिमो। वसन्त इव मूर्तिमान्। वसन्त इव मूर्तिमान्। श्मशानचैत्यप्रतिमो। श्मशानचैत्यप्रतिमो। भूषितोऽपि भयङ्करः। भूषितोऽपि भयङ्करः। श्मशानचैत्यप्रतिमो। श्मशानचैत्यप्रतिमो। भूषितोऽपि भयङ्करः। भूषितोऽपि भयङ्करः। सकल्पवृक्षप्रतिमो वसन्त इव मूर्तिमान्। श्मशानचैत्यप्रतिमो भूषितोऽपि भयङ्करः। अवेक्षमाणो वैदेहीम्। अवेक्षमाणो वैदेहीम्। कोपसंरक्तलोचनः। कोपसंरक्तलोचनः। अवेक्षमाणो वैदेहीम्। अवेक्षमाणो वैदेहीम्। कोपसंरक्तलोचनः। कोपसंरक्तलोचनः। उवाच रावणः सीताम्। उवाच रावणः सीताम्। भुजङ्ग इव निःश्वसन्। भुजङ्ग इव निःश्वसन्। उवाच रावणः सीताम्। उवाच रावणः सीताम्। भुजङ्ग इव निःश्वसन्। भुजङ्ग इव निःश्वसन्। अवेक्षमाणो वैदेहीम् कोपसंरक्तलोचनः। उवाच रावणः सीताम् भुजङ्ग इव निःश्वसन्।